ओम भद्रं कर्णे भी श्रृणुयाम देवा भद्रं पशेमाक्ष भीर्जद्रास्तिरैरङ्गैतुष्टुभां सस्तनुभिः व्यसेम देवहितं जदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न सर्ख्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शांति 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 ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दत्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं रतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारं अवश्रोतारं अवदातारं अवधातारं अवानुजानमवशिष्यम् अवपश्चादादव पुरस्तादवोत्तरादादव दक्षिणदादव चोर्ध्वादादवाधरादाद सर्वतो मां पाहि पाहि समन्तात्वं वाङ्मयः त्वं चिन्मयः त्वमानन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वतो जायते सर्वं जगदिदं त्वतः तिष्ठति सर्वं जगदिदं त्वयि लयमीष्यति सर्वं जगदिदं त्वयि प्रतीति त्वं भूमिरापनलो नीलो नव त्वं चत्वारि वाग्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रत्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्मभूर्भुवस्वरूम् गणादिं पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्मारः परतरः अर्धेन्दुलसि दन्तारेण रुद्धम् एतत्तव मनुष्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्मारशान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः शैषा गणेश विद्या गणकृषी निसृत् गायत्री छन्द गणपतिर्देवताम् ओङ्कं गणपतये नमः एकदन्ताय विद्महे वक्रतुन्दाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं सूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति जो नित्यं स योगि योगिनां वरः नमो भ्रातपतये नमो गणपतये नमः प्रवतपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्ननाशिनि शिवसुताय श्री वरदमूर्तये नमो नमः एतदथर्वशीर्षं यो धीते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतपापं नाशयति प्रातरधीयानो रात्रिकृतपापं नाशयति सायं प्रातः ब्रह्मानः पापो पापो भवति सर्वत्राधि ज्ञानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीषमशिष्याय न देयं यो दधि मोहादास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तां तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनस्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यम् ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति जो दुर्बङ्कुरीर्जगति स वैश्रवणोपमो भवति जो लाजैर्जगति
शाजशोभान भवति समीधावान भवति यो मोदक सहस्रेण जजति स वांछित फलम वाप्नोति जसाज समिद्भिर् जजति स सर्वं लभते स सर्वं लभते अस्तौ ब्राह्मणान् समग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जप्त्वा स सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्ववित् भवति स सर्ववित् भवति य एवं वेद इत्युपनिषद् ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पशेमाख्यभिर्जजत्रातिरैरङ्गैः तुष्टो वांसस्तनुभिर्यतेम देवहितं यदायुः सति न इन्द्रो वृद्धस्रवाः सति न पूषा विश्ववेदाः सति न सर्गो हरितनेमिः सति नो बृहस्पतिर्दधातुः शान्ति शान्ति शान्तिः ॐ अथ श्री गणेश सूक्तम् आतो न इन्द्र क्षुमन्तम् चित्रम् ग्राभम् सङ्ग्रवाय महास्ति दक्षिणेन विद्वाहित्वा तु वि कूर्मीम् तु विदेष्णम् तु वि मघम् तु वि मातृमवोभिः न हेत्वा सुरदेवा नमर्ता सुदित्सम् तम् भीमम् न गाङ्गारयन्ते एतोन्निन्द्रम् तवामीशानं वस्वः स्वराजं न राधसा मर्तिसन्नः प्रस्तोषदुपगासि सत्सवत्सामगीयमानाम् अभिराधसा जुगूरत आनोभर दक्षिणीनाभिशबीन ब्रमृष्व इन्द्रमानो वसो निर्वाग उपक्रम स्वाभरदृशता दृष्णो जनानाम् अदा सुस्तरस्य वेदः इन्द्र या ऊनुते अस्ति वाजो विप्रेभिः स नीत्वः अस्माभिः सुतम् स नूहि सद्यो जुवस्ति वाजा अस्मभ्यम् विश्वचन्द्राः वश्ये च मक्षुजरन्ते नीसुसीद गणपते गणेषु त्वामाहुर्विप्रथमम् कवीनाम् नारुते त्वत्क्रियते किञ्च नारि महामर्कम् मघवम् चित्रवर्च अभीख्यान मघवन्नाधमानाम् सखे बोधि वसुपते सखीनाम् रणम् कृधि रणम् कृच्छत्य सुस्मा भक्ते चिदाभजाराय अस्माम् ॐ गणानाम् त्वा गणपति गुङ्गवामहे नामुपमस्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पद आनः सुनन्नोतिभिः सीदसाधनम् ॐ शान्ति शान्ति शान्तिः ॐ श्रीमहागणपतये नमः शुद्धोदकस्नानम् समर्पयामि स्नानङ्गम् आतमनियम् आतमनियम् समर्पयामि ॐ गङ्गणपतये नमः।